ॐ अथ श्रीशङ्कटाष्टकस्तोत्रम् ध्यानम्। ध्यायेऽहं परमेश्वरीं दशभुजां नेत्रत्रयोद्भूषितां सद्यः सङ्कटतारिणीं गुणमयीं आरक्तवर्णां शुभाम् अक्षस्रग्जलपूर्णकुम्भकमलं शङ्खं गदां बिभ्रतीं त्रैशूलं डमरुश्च खड्गविधृतां चक्राभयाढ्यां परां। नारद उवाच जयगेशव्यमुनिश्रेष्ठ सर्वज्ञसुखदायक आख्यातानि सुपुण्यानि श्रुतानि त्वत्प्रसादतः न तृप्तिमधिगच्छामि तव वाग्मृतेन च वदस्वैकं महाभाग सङ्कटाख्यानमुत्तमम् इति तस्य वचः श्रुत्वा जयगेशव्यो ब्रवीत्ततः सङ्कष्टनाशनं स्तोत्रं शृणु देवर्षि सत्तम। द्वापरे तु पुरावृत्ते भ्रष्टराज्यो युधिष्ठिरः भ्रातृभिः सहितो राज्य निर्वेदं परमङ्गतः। तदानीं तु ततः काशीं पुरीं यातो महामुनिः मार्कण्डेय इति ख्यातः सह शिष्यैर्महायशाः तं दृष्ट्वा स समुत्थाय प्रणिपत्य सुपूजितः किमर्थं म्लानवदनमेतत्त्वं मां निवेदय। युधिष्ठिर उवाच सङ्कष्टं मे महत्प्राप्तमेतादृग्वदनं ततः एतन्निवारणोपायं किञ्चित् ब्रूहि मुने मम। मार्कण्डेय उवाच आनन्दकानने देवी सङ्कटानां विसृता वीरेश्वरोत्तरे भागे पूर्वं चन्द्रेश्वरस्य च शृणु नामाष्टकं तस्याः सर्वसिद्धिकरं नृणां सङ्कटाप्रथमं नाम द्वितीयं विजया तथा तृतीयं कामदा प्रोक्तं चतुर्थं दुःखहारिणी शर्वाणि पञ्चमं नाम षष्ठं कात्यायनी तथा सप्तमं भीमनयना सर्वरोगहराष्टमं नामाष्टकमिदं पुण्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् पाठयेद्वापि नरो मुच्येत सङ्कटात् इत्युक्त्वा तु द्विजश्रेष्ठमृषिर्वाराणसीं ययौ इति तस्य वचः श्रुत्वा नारदो हर्षनिर्भरः ततः सम्पूज्यतां देवीं वीरेश्वरसमन्वितां भुजैस्तु दशभिर्युक्तां लोचनत्रयभूषितां मालाकमण्डलयुतां पद्मशङ्खगदायुतां त्रिशूलडमरुधरां खड्गचर्मविभूषितां वरदाभयहस्तां तां प्रणम्य विधिनन्दनः वरत्रयं गृहीत्वा तु ततो विष्णुपुरं ययौ। एतत् स्तोत्रस्य पठनं पुत्रपौत्रविवर्धनं सङ्कष्टनाशनं चैव त्रिषु लोकेषु विस्तृतं गोपनीयं प्रयत्नेन महाबन्ध्या प्रसूतिकृत्। ध्यायेऽहं परमेश्वरीं दशभुजां नेत्रत्रयोद्भूषितां सद्यः सङ्कटतारिणीं गुणमयीं आरक्तवर्णां शुभाम् अक्षस्रग्जलपूर्णकुम्भकमलं शङ्खं गदां बिभ्रतीं त्रैशूलं डमरुश्च खड्गविधृतां चक्राभयाढ्यां परां। नारद उवाच जयगेशव्यमुनिश्रेष्ठ सर्वज्ञसुखदायक आख्यातानि सुपुण्यानि श्रुतानि त्वत्प्रसादतः न तृप्तिमधिगच्छामि तव वाग्मृतेन च वदस्वैकं महाभाग सङ्कटाख्यानमुत्तमम् इति तस्य वचः श्रुत्वा जयगेशव्यो ब्रवीत्ततः सङ्कष्टनाशनं स्तोत्रं शृणु देवर्षि सत्तम। द्वापरे तु पुरावृत्ते भ्रष्टराज्यो युधिष्ठिरः भ्रातृभिः सहितो राज्य निर्वेदं परमङ्गतः। तदानीं तु ततः काशीं पुरीं यातो महामुनिः
मार्कण्डेय इति ख्यातः सह शिष्यैर्महायशाः तं दृष्ट्वा स समुत्थाय प्रणिपत्य सुपूजितः किमर्थं म्लानवदनमेतत् त्वं मां निवेदय। युधिष्ठिर उवाच संकष्टं मे महत्प्राप्तमेतादृग्वदनं ततः एतन्निवारणोपायं किञ्चित् ब्रूहि मुने मम। मार्कण्डेय उवाच आनन्दकानने देवी सङ्कटानां विसृता वीरेश्वरोत्तरे भागे पूर्वं चन्द्रेश्वरस्य च शृणु नामाष्टकं तस्याः सर्वसिद्धिकरं नृणां सङ्कटा प्रथमं नाम द्वितीयं विजया तथा तृतीयं कामदा प्रोक्तं चतुर्थं दुःखहारिणी सर्वाणि पञ्चमं नाम षष्ठं कात्यायनी तथा सप्तमं भीमनयना सर्वरोगहराष्टमं नामाष्टकमिदं पुण्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् पाठयेद्वापि नरो मुच्येत सङ्कटा। इत्युक्त्वा तु द्विजश्रेष्ठमृषिर्वाराणसीं ययौ इति तस्य वचः श्रुत्वा नारदो हर्षनिर्भरः ततः सम्पूज्यतां देवीं वीरेश्वरसमन्वितां भुजैस्तु दशभिर्युक्तां लोचनत्रयभूषितां मालाकमण्डलयुतां पद्मशङ्खगदायुतां त्रिशूलडमरुधरां खड्गचर्मविभूषितां वरदाभयहस्तां तां प्रणम्य विधिनन्दनः वरत्रयं गृहीत्वा तु ततो विष्णुपुरं ययौ। एतत् स्तोत्रस्य पठनं पुत्रपौत्रविवर्धनं सङ्कष्टनाशनं चैव त्रिषु लोकेषु विस्तृतं गोपनीयं प्रयत्नेन महाबन्ध्या प्रसूतिकृत् ध्यायेऽहं परमेश्वरीं दशभुजां नेत्रत्रयोद्भूषितां सद्यः सङ्कटतारिणीं गुणमयीम् आरक्तवर्णां शुभाम् अक्षस्रग्जलपूर्णकुम्भकमलं शङ्खं गदां बिभ्रतीं त्रैशूलं डमरुश्च खड्गविधृतां चक्राभयाढ्यां परां। नारद उवाच जैगेशव्यमुनिश्रेष्ठ सर्वज्ञसुखदायक आख्यातानि सुपुण्यानि श्रुतानि त्वत्प्रसादतः न तृप्तिमधिगच्छामि तव वाग्मृतेन च वदस्वैकं महाभाग सङ्कटाख्यानमुत्तमम्। इति तस्य वचः श्रुत्वा जैगेशव्यो ब्रवीत्ततः सङ्कष्टनाशनं स्तोत्रं शृणु देवर्षि सत्तमा द्वापरे तु पुरावृत्ते भ्रष्टराज्यो युधिष्ठिरः भ्रातृभिः सहितो राज्य निर्वेदं परमङ्गतः तदानीं तु ततः काशीं पुरीं यातो महामुनिः मार्कण्डेय इति ख्यातः सह शिष्यैर्महायशाः तं दृष्ट्वा स समुत्थाय प्रणिपत्य सुपूजितः किमर्थं म्लानवदनमेतत् त्वं मां निवेदय। युधिष्ठिर उवाच संकष्टं मे महत्प्राप्तमेतादृग्वदनं ततः एतन्निवारणोपायं किञ्चित् ब्रूहि मुने मम। मार्कण्डेय उवाच आनन्दकानने देवी सङ्कटानां विसृता वीरेश्वरोत्तरे भागे पूर्वं चन्द्रेश्वरस्य च शृणु नामाष्टकं तस्याः सर्वसिद्धिकरं नृणां सङ्कटा प्रथमं नाम द्वितीयं विजया तथा तृतीयं कामदा प्रोक्तं चतुर्थं दुःखहारिणी सर्वाणि पञ्चमं नाम षष्ठं कात्यायनी तथा सप्तमं भीमनयना सर्वरोगहराष्टमं नामाष्टकमिदं पुण्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् पाठयेद्वापि नरो मुच्येत सङ्कटा। इत्युक्त्वा तु द्विजश्रेष्ठमृषिर्वाराणसीं ययौ इति तस्य वचः श्रुत्वा नारदो हर्षनिर्भरः ततः सम्पूज्यतां देवीं वीरेश्वरसमन्वितां
भुजैस्तु दशभिर्युक्तां लोचनत्रयभूषितां मालाकमण्डलयुतां पद्मशङ्खगदायुतां त्रिशूलडमरुधरां खड्गचर्मविभूषितां वरदाभयहस्तां तां प्रणम्य विधिनन्दनः वरत्रयं गृहीत्वा तु ततो विष्णुपुरं ययौ। एतत् स्तोत्रस्य पठनं पुत्रपौत्रविवर्धनं संकष्टनाशनं चैव त्रिषु लोकेषु विस्तृतं गोपनीयं प्रयत्नेन महाबन्ध्या प्रसूतिकृत् ध्यायेऽहं परमेश्वरीं दशभुजां नेत्रत्रयोद्भूषितां सद्यः सङ्कटतारिणीं गुणमयीम् आरक्तवर्णां शुभाम् अक्षस्रग्जलपूर्णकुम्भकमलं शङ्खं गदां बिभ्रतीं त्रैशूलं डमरुश्च खड्गविधृतां चक्राभयाढ्यां परां। नारद उवाच जैगेशव्यमुनिश्रेष्ठ सर्वज्ञसुखदायक आख्यातानि सुपुण्यानि श्रुतानि त्वत्प्रसादतः न तृप्तिमधिगच्छामि तव वाग्मृतेन च वदस्वैकं महाभाग सङ्कटाख्यानमुत्तमम् इति तस्य वचः श्रुत्वा जैगेशव्यो ब्रवीत्ततः सङ्कष्टनाशनं स्तोत्रं शृणु देवर्षि सत्तम। द्वापरे तु पुरावृत्ते भ्रष्टराज्यो युधिष्ठिरः भ्रातृभिः सहितो राज्य निर्वेदं परमङ्गतः तदानीं तु ततः काशीं पुरीं यातो महामुनिः मार्कण्डेय इति ख्यातः सह शिष्यैर्महायशाः तं दृष्ट्वा स समुत्थाय प्रणिपत्य सुपूजितः किमर्थं म्लानवदनमेतत् त्वं मां निवेदय। युधिष्ठिर उवाच सङ्कष्टं मे महत्प्राप्तमेतादृग्वदनं ततः एतन्निवारणोपायं किञ्चित् ब्रूहि मुने मम। मार्कण्डेय उवाच आनन्दकानने देवे सङ्कटानां विसृता वीरेश्वरोत्तरे भागे पूर्वं चन्द्रेश्वरस्य च शृणु नामाष्टकं तस्याः सर्वसिद्धिकरं नृणां सङ्कटाप्रथमं नाम द्वितीयं विजया तथा तृतीयं कामदा प्रोक्तं चतुर्थं दुःखहारिणी शर्वाणि पञ्चमं नाम षष्ठं कात्यायनी तथा सप्तमं भीमनयना सर्वरोगहराष्टमं नामाष्टकमिदं पुण्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् पाठयेद्वापि नरो मुच्येत सङ्कटात् इत्युक्त्वा तु द्विजश्रेष्ठमृषिर्वाराणसीं ययौ। इति तस्य वचः श्रुत्वा नारदो हर्षनिर्भरः ततः सम्पूज्यतां देवीं वीरेश्वरसमन्वितां भुजैस्तु दशभिर्युक्तां लोचनत्रयभूषितां मालाकमण्डलयुतां पद्मशङ्खगदायुतां त्रिशूलडमरुधरां खड्गचर्मविभूषितां वरदाभयहस्तां तां प्रणम्य विधिनन्दनः वरत्रयं गृहीत्वा तु ततो विष्णुपुरं ययौ। एतत् स्तोत्रस्य पठनं पुत्रपौत्रविवर्धनं सङ्कष्टनाशनं चैव त्रिषु लोकेषु विस्तृतं गोपनीयं प्रयत्नेन महाबन्ध्या प्रसूतिकृत् ध्यायेऽहं परमेश्वरीं दशभुजां नेत्रत्रयोद्भूषितां सद्यः सङ्कटतारिणीं गुणमयीम् आरक्तवर्णां शुभाम् अक्षस्रग्जलपूर्णकुम्भकमलं शङ्खं गदां बिभ्रतीं त्रैशूलं डमरुश्च खड्गविधृतां चक्राभयाढ्यां परां। नारद उवाच जैगेशव्यमुनिश्रेष्ठ सर्वज्ञसुखदायक आख्यातानि सुपुण्यानि श्रुतानि त्वत्प्रसादतः न तृप्तिमधिगच्छामि तव वाग्मृतेन च वदस्वैकं महाभाग सङ्कटाख्यानमुत्तमम्
इति तस्य वचः श्रुत्वा जैगेषव्यो ब्रवीत्ततः सङ्कष्टनाशनं स्तोत्रं शृणु देवर्षि सत्तम द्वापरे तु पुरावृत्ते भ्रष्टराज्यो युधिष्ठिरः भ्रातृभिः सहितो राज्य निर्वेदं परमङ्गतः तदानीं तु ततः काशीं पुरीं यातो महामुनिः मार्कण्डेय इति ख्यातः सह शिष्यैर्महायशाः तं दृष्ट्वा स समुत्थाय प्रणिपत्य सुपूजितः किमर्थं म्लानवदनमेतत् त्वं मां निवेदय युधिष्ठिर उवाच सङ्कष्टं मे महत्प्राप्तमेतादृग्वदनं ततः एतन्निवारणोपायं किञ्चित् ब्रूहि मुने मम मार्कण्डेय उवाच आनन्दकानने देवी सङ्कटानां विसृता वीरेश्वरोत्तरे भागे पूर्वं चन्द्रेश्वरस्य च शृणु नामाष्टकं तस्याः सर्वसिद्धिकरं नृणां सङ्कटा प्रथमं नाम द्वितीयं विजया तथा तृतीयं कामदा प्रोक्तं चतुर्थं दुःखहारिणी शर्वाणि पञ्चमं नाम षष्ठं कात्यायनी तथा सप्तमं भीमनयना सर्वरोगहराष्टमं नामाष्टकमिदं पुण्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् पाठयेद्वापि नरो मुच्येत सङ्कटा इत्युक्त्वा तु द्विजश्रेष्ठमृषिर्वाराणसीं ययौ इति तस्य वचः श्रुत्वा नारदो हर्षनिर्भरः ततः सम्पूज्यतां देवीं वीरेश्वरसमन्वितां भुजैस्तु दशभिर्युक्तां लोचनत्रयभूषितां मालाकमण्डलयुतां पद्मशङ्खगदायुतां त्रिशूलडमरुधरां खड्गचर्मविभूषितां वरदाभयहस्तां तां प्रणम्य विधिनन्दनः वरत्रयं गृहीत्वा तु ततो विष्णुपुरं ययौ एतत् स्तोत्रस्य पठनं पुत्रपौत्रविवर्धनं सङ्कष्टनाशनं चैव त्रिषु लोकेषु विस्तृतं गोपनीयं प्रयत्नेन महाबन्ध्या प्रसूतिकृत् ध्यायेऽहं परमेश्वरीं दशभुजां नेत्रत्रयोद्भूषितां सद्यः सङ्कटतारिणीं गुणमयीम् आरक्तवर्णां शुभाम् अक्षस्रग्जलपूर्णकुम्भकमलं शङ्खं गदां बिभ्रतीं त्रैशूलं डमरुश्च खड्गविधृतां चक्राभयाढ्यां परां नारद उवाच जैगेषव्यमुनिश्रेष्ठ सर्वज्ञसुखदायक आख्यातानि सुपुण्यानि श्रुतानि त्वत्प्रसादतः न तृप्तिमधिगच्छामि तव वाग्मृतेन च वदस्वैकं महाभाग सङ्कटाख्यानमुत्तमम् इति तस्य वचः श्रुत्वा जैगेषव्यो ब्रवीत्ततः सङ्कष्टनाशनं स्तोत्रं शृणु देवर्षि सत्तम द्वापरे तु पुरावृत्ते भ्रष्टराज्यो युधिष्ठिरः भ्रातृभिः सहितो राज्य निर्वेदं परमङ्गतः तदानीं तु ततः काशीं पुरीं यातो महामुनिः मार्कण्डेय इति ख्यातः सह शिष्यैर्महायशाः तं दृष्ट्वा स समुत्थाय प्रणिपत्य सुपूजितः किमर्थं म्लानवदनमेतत् त्वं मां निवेदय युधिष्ठिर उवाच सङ्कष्टं मे महत्प्राप्तमेतादृग्वदनं ततः एतन्निवारणोपायं किञ्चित् ब्रूहि मुने मम मार्कण्डेय उवाच आनन्दकानने देवी सङ्कटानां विसृता वीरेश्वरोत्तरे भागे पूर्वं चन्द्रेश्वरस्य च शृणु नामाष्टकं तस्याः सर्वसिद्धिकरं नृणां सङ्कटा प्रथमं नाम द्वितीयं विजया तथा तृतीयं कामदा प्रोक्तं चतुर्थं दुःखहारिणी शर्वाणि पञ्चमं नाम षष्ठं कात्यायनी तथा
सप्तमं भीमनयना सर्वरोगहराष्टमं नामाष्टकमिदं पुण्यं त्रिसन्ध्यं श्रद्धयान्वितः यः पठेत् पाठयेद्वापि नरो मुच्येत सङ्कटात् इत्युक्त्वा तु द्विजश्रेष्ठमृषिर्वाराणसीं ययौ इति तस्य वचः श्रुत्वा नारदो हर्षनिर्भरः ततः सम्पूज्यतां देवीं वीरेश्वरसमन्वितां भुजैस्तु दशभिर्युक्तां लोचनत्रयभूषितां मालाकमण्डलयुतां पद्मशङ्खगदायुतां त्रिशूलडमरुधरां खड्गचर्मविभूषितां वरदाभयहस्तां तां प्रणम्य विधिनन्दनः वरत्रयं गृहीत्वा तु ततो विष्णुपुरं ययौ एतत् स्तोत्रस्य पठनं पुत्रपौत्रविवर्धनं सङ्कष्टनाशनं चैव त्रिषु लोकेषु विस्तृतं गोपनीयं प्रयत्नेन महाबन्ध्या प्रसूतिकृत् इति श्रीपद्मपुराणे सङ्कटाष्टकस्तोत्रं सम्पूर्णम्।